ॐ श्रौत्रार्हन्ति जणैर्पुण्यैर्महर्षिभिर्हृदिवन्तोष्टूयमानोऽप्यगुणो विभुर्विजयते तरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र तिङन्ते यङ्लुक् प्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे 11 पाठः गतपाठः प्रवृत्तः। अस्मिन् 11 पाठे तत्र आदौ तावत् भाष्ये ध्वनितः सिद्धान्तः यत् यकारवकारान्तानां तूढभाविनां यङ्लुक् नास्ति इति पठितः। तत्र उक्तं यत् छोः षूडनुनासिक इति सूत्रे भाष्ये ध्वनितं कैयटेन स्पष्टीकृतम्। इदञ्च छोः इति यत्रोढ् तद्विषयकं ज्वरत्वर इत्यूढभाविनोः सिरिविमव्योस्तु यङ्लुग् अस्त्येव इति न्याय्यम्। ततः माधवादिसम्मतञ्च इति पठितम्। ततः मव्यबन्धने अयं यान्तः ऊठभावी भवति इति कृत्वा, नाम छोः षूडनुनासिके च इत्यनेन अत्र ऊठ् सम्भवति इति कृत्वा अत्र यङ्लुक् न भवति। ततः तेवृदेवृदेवने इत्यादयः वान्ताः भवन्ति, अत्रापि छोः षूडनुनासिके च इत्यनेन ऊठ् सम्भवति इति कृत्वा प्रकृते यङ्लुङन्ताः प्रयोगाः न भवन्ति। एवमेव अन्येषु अपि द्रष्टव्यं, ये ऊढभाविनः सन्ति यान्ताः वान्ताः वा तत्र यङ्लुङन्तप्रयोगाः न भवन्ति इत्युच्यते, इति सिद्धान्त्यते। ततः हयगतौ अयं यकारान्तः, परन्तु अत्र छोः षूडनुनासिके इति अथवा कथञ्चिदपि ऊठ् न सम्भवति, ऊठभावी अयं नास्ति इति कृत्वा अस्य तु जाहयति जाहयीति जाहति इत्यादीनि यङ्लुङन्तानि रूपाणि भवन्ति एव। ततः हर्यगतिकान्त्योः इत्यपि धातुः अस्माभिः पठितः। अयमपि यकारान्तः, परन्तु ऊढभावी नास्ति इति कृत्वा प्रकृते अपि जाहर्जीति जाहर्ति इत्यादीनि यङ्लुङन्तानि रूपाणि भवन्त्येव इति तत्र विशेषः पठितः। तदनन्तरं ज्वरत्वर इत्यादि सूत्रद्वारा वकारान्तधातूनां तत्र ऊठ् सम्भवति, नाम ये अत्र परिगणिताः धातवः तेषु एव मव इति एकः धातुः भवति इति कृत्वा तत्र ऊठ् विधानम् आरब्धम् अथवा ग्रन्थकारेण उक्तं। तत्सम्बद्धं सूत्रम् अस्माभिः पठितं। ज्वरत्वरस्रिव्यविमवामुपधायाश्च इति अस्य सूत्रस्य च तत्र अर्थः दृष्टः। ज्वरादीनाम् उपधावकारस्य ऊठ् स्यात् क्वौ झलादौ अनुनासिकादौ च प्रत्यये इति तत्र पठितम्। ततः उक्तम् अत्र ङिति इति नानुवर्तते इति। अवतेस्तुनि ओतुरिति दर्शनात् इत्युक्तम्। एवं खलु। अतः नाम ङिति इति यदि अनुवर्तेत तर्हि तु ओतु इत्यत्र गुणः एव न स्यात्। एवं खलु। यतोहि अवधातोः औणादिकः तुन् प्रत्ययः कृतः, अकारवकारयोः द्वयोः स्थाने ऊठ् तस्य गुणः ओतुः इति भवति। ङितित्यनुवृत्तु नाम ङित् इति यदि अनुवर्तेत तर्हि तु तन्न स्यात्। नाम तन्नाम प्रकृते तुनि परतः
ऊठ एव न भवति स्म इति भावः। यतोहि तुन् यः अस्ति सः क्ङित् नास्ति, अतः क्ङित् इति नानुवर्तते इति अस्माभिः पठितम्। गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थमासन्। ज्वरत्वरस्रिव्यविमवामुपधायाश्च ज्वरत्वरस्रिवि अवि मव् येषां द्वन्द्वः क्षोः षूडनासिके इत्यतः वकारग्रहणम् ऊठग्रहणम् अनुनासिके इति च अनुवर्तते। छस्य श इति नानुवर्तते। ज्वरादिषु छस्य अभावेन असम्भवात् अनुनासिकस्य कुज्झलोः क्ङिति इत्यतः कुज्झलोरिति च अनुवर्तते। चकारो वकारसमुच्चयार्थः तदाह ज्वरादीनामिति अवतेस्तुनीति अवधातोः रमणादिके तुन् प्रत्यये कृते अकारवकारयोरूठितस्य गुणे ओतुरिति दृश्यते। क्ङितीत्यनुवृत्तौ तु तन्न स्यात् इति भावः इति एतावत् पर्यन्तश्च व्याख्याभागः अस्माभिः गते पाठे पठितः। ततः तत्र एवम् अग्रिमस्य पाठस्य आरम्भः कर्तव्यः वर्तते। अयं गतपाठः 11 पाठः अस्माकं क्रमे प्रवृत्तः अभूत्। अधुना तावत् तिङन्ते यङ्लुक् प्रकरणस्य अस्य अस्माकं क्रमे 12 पाठः आरब्धो भवति। अग्रे व्याख्याता कथयति ओम् इति मूलं पश्यामश्चेत् तत्र उक्तम् अनुनासिकग्रहणं च अनुवर्तते। नाम क्ङिति इति तु नानुवर्तते इति पूर्वमुक्तं, परन्तु ज्वरत्वर इति सूत्रे अनुनासिकग्रहणं तु अनुवर्तते एव। कुतः? नाम लक्ष्यानुरोधेन तथा व्याख्यानं क्रियते। लक्ष्यं किम्? ओम् इति लक्ष्यम् अस्ति। तद् मूले कथयति अवतेर्मन् प्रत्यये तस्य टिलोपे ओम् इति दर्शनात् ओम् इति अत्र प्रयोजनं भवति अनुनासिकग्रहणस्य स्वीकारे। कथं तत् प्रतिपादयति? अवतेष्टिलोपश्च इत्यौणादिकसूत्रम् औणादिषु पठ्यते सूत्रं, पठिष्यते अस्माभिरपि अग्रे कृदन्तेषु। कथयति अवरक्षणे इति धातोः मन् प्रत्ययः स्यात्, प्रत्ययस्य टेर्लोपश्च इति तदर्थः। अवधातोः मन् प्रत्ययः अव मन् इति स्थितिः। समीचीनं। मनः टेर्लोपो भवति। मन् इत्यत्र प्रत्यये कः टिभागः? अन् इति। किम् अवशिष्यते? म अवशिष्यते। का स्थितिः लब्धा? अवु म। एवं खलु। इदानीम् अव इत्यत्र अव इत्येतस्य ज्वरतर इत्यनेन ऊठादेशः उ म उ म तदनन्तरं सार्वधातुकारधातु इत्यनेन गुणः ओम् ओम् इति रूपं सिद्धं भवति। एवं खलु। इदानीं यदि अनुनासिके इति नानुवर्तेत तर्हि सूत्रार्थः कथं स्यात्? ज्वरादीनाम् उपधावकारयोः ऊठ स्यात् कौझलादौ च प्रत्यये तावदेव, अनुनासिके इति न स्यात्। तथा चेत् एषः मन् तु क्वि नास्ति, अयं मन् झलादिरपि नास्ति। मकारः झल्प्रत्याहारात् बहिर्भूतः खलु। अतः कारणादेव प्रकृते अतश्च प्रकृते ऊठ एव न स्यात्। औम् वकारस्य लोपे सति अम् इति एव स्यात्, ओम् इति न स्यात्। लोपोयोर्वलि इत्यनेन वकारस्य लोपे सति अम् इत्येव स्यात्, ओम् इति न स्यात् इति भावः। एवं खलु। ततः कथयति तदेव तथा च अवम इति स्थिते उपधाभूतस्य अकारस्य वकारस्य च ऊठितस्य गुणे ओम् इति दृश्यते। अतः ओम् इत्येतस्य सिद्ध्यर्थं प्रकृते अनुनासिकग्रहणं कर्तव्यमेव इत्युच्यते। सम्यक्। कथयति ज्वरत्वर इति अनुनासिकग्रहणाननुवृत्तौ तु मनि परे अवतेरूढ न स्यात्, क्विझलोरेव तद्विधिलाभः इति भावः। एवं खलु। तदेव सर्वम् उक्तमेव अस्मिन् विषये, नाम व्याख्यातमेव। इति अग्रे कथयति ऊठिपिरीति मूले कथयति ईडभावे ऊठिपिति गुणः। ईडभावपक्षे आदौ कथयन्नस्ति। नाम धातुः कः? मव, बन्धने इति धातुः आरब्धः खलु। कथयति मव धातोः यङ्लुक्
द्वित्वम् अभ्यासदीर्घः इत्यादिकं मामवति इति स्थितिः जायते। कथयति इति स्थिते ईडभावे ईडभावपक्षे अकारवकारयोः एकस्मिन् ऊढि मामव इत्यत्र अकारवकारः यः अस्ति तस्य ऊढि किं जायते मामूति कथयति तिपः पित्वेन ङित्वा भावादूकारस्य गुणे मोमोति इति रूपमित्यर्थः। एवं खलु। उपधायाः वकारस्य च प्रत्येकम् ऊठ् इति पक्षे सवर्णदीर्घः। उपधायाः वकारस्य च प्रत्येकं नाम पृथक् पृथक् ऊठ् इति चेत् तदा सवर्णदीर्घेनापि ऊ इत्येव खलु लभ्यते। ऊ द्वयस्यापि ऊ इत्येव लभ्यते खलु। नाम मामव इत्यत्र उपधाभूतः यः अकारः तत्रापि यदि ऊठ् कृतः ऊ इत्यत्रापि ऊठ् कृतः तर्हि सवर्णदीर्घेण ऊ इत्येव लभ्यते खलु। कथयति पक्षद्वयमपि एकः पूर्वपरयोः इत्यत्र भाष्ये स्पष्टं। तत्र नाम पक्षद्वयमपि एवमस्ति। उपधायाः वकारस्य पृथक् पृथक्तया ऊठ् भवति। उभयोः स्थाने एक एव ऊठ् भवति। एवं रीत्या पक्षद्वयमपि अस्ति इति भावः। अग्रे कथयति ईट् पक्षे आह मामवीति। एवं खलु। तर्हि तत्र किमपि नास्ति। मामव तिप् ईटि मामवीति परतः निमित्तं नास्ति अतः ऊठ् न भवति। तदेव कथयति व्याख्याता अत्र ऊठ् न क्वौ झलादौ अनुनासिकादौ च प्रत्यये परे तद्विधानात्। एवं खलु। द्विवचने कथयति मामूतः। व्याख्याता कथयति अकारवकारयोरूढि तसौ ङित्वान् नौण इति भावः इति द्विवचने। बहुवचने मामवति इति कथयति अदभ्यस्तात् इति अत्। एवं खलु। इति प्रथमपुरुषः। मध्यमपुरुषे कथयति मामवीषि इति सिद्धवतकृत्याः नाम ईटः पक्षे मामवीषि इति भवति। तद् सिद्धवतकृत्याः मामोषि इति मूले मामोषि कथयति झलवर्गत्वाद् ऊठ् गुणः यथा प्रथमपुरुषस्य एकवचने मामोति इति साधितं तद्वदेव प्रत्ययभेदः तावदेव। द्विवचने मामूथः बहुवचने मामूथा। एवं खलु। अग्रे कथयति मामवीमि इति सिद्धवतकृत्याः मामोतीति मामोमि इति मूले अस्ति खलु मामोमि। पुनः पुनः अतिशयेन वा बध्नामि इति अर्थः। बन्धनार्थे खलु अवधातुः। अतः कथयति अनुनासिकपरकत्वात् ऊठ् गुणः इति भावः। द्विवचने मामावः इति मूले दत्तमस्ति। कथयति मामाव वस् इति स्थिते परनिमित्ताभावादूठ् न परतः वसः वकारः निमित्तं न भवति ऊठे। अतः लोपविवर्बलि इति लोपः इति कथयति लोपविवर्बलि इति वलोपे अतो दीर्घो इति दीर्घः। एवं खलु। अतः मामावः इति भवति। मामूमः कथयति मामव अस् इति स्थिते अनुनासिकपरकत्वाद् ऊठ् अत्र अनुनासिकपरकत्वमस्ति खलु निमित्तमस्ति खलु अतः ऊठ् भवति। एवं खलु। कथयति ङित्वान् न गुणः। ङित्वं कथं सार्वधातुकमपित् इति खलु ङित्वं भवति। अतः ङित्वात् प्रकृते गुणो न भवति इति भावः। इति प्रथमपुरुषस्य इमानि क्षन्तव्यः लट्लकारस्य इमानि रूपाणि भवन्ति। इदानीम् अग्रे लिटः क्रीन् इति रूपम् उक्तमस्ति व्याख्यात्रा। तत् कथयामः नाम तत्र रूपाणि आदौ वदामः। आदौ क्रीन् इति मामवाञ्चकार मामवाञ्चक्रतुः मामवाञ्चक्रुः मामवाञ्चकर्थ मामवाञ्चक्रथुः मामवाञ्चक्र मामवाञ्चकार मामवाञ्चकर मामवाञ्चकृव मामवाञ्चकृम। सम्यक् लुटि मामविता मामवितारौ मामवितारः मामवितासि मामवितास्थः मामवितास्थः मामवितास्मि मामवितास्वः नैव भूयिलिटि अपि वक्तव्यं खलु तन्न मया उक्तम्। अस्तु क्षन्तव्यः पुनः वदामि भूयिलिटि मामवाम्बभूव मामवाम्बभूवतुः मामवाम्बभूवुः मामवाम्बभूविध मामवाम्बभूवतुः मामवाम्बभूव मामवाम्बभूव मामवाम्बभूविव मामवाम्बभूविम असिलिटि मामवामास मामवामासतुः मामवामासुः मामवामासिथ मामवामासथुः मामवामास मामवामास मामवामासिव मामवामासिम। सम्यक्। अधुना लुटि मामविता मामवितारौ मामवितारः मामवितासि मामवितास्थः मामवितास्थः
मामवितास्मि मामवितास्वः मामवितास्मः लृडि मामविष्यति मामविष्यतः मामविष्यन्ति मामविष्यसि मामविष्यत्थः मामविष्यथः मामविष्यामि मामविष्यावः मामविष्यामः लोटि कथयति लोटि आह मामोत्विति मूले अस्ति खलु मामोतु परन्तु अत्रापि ईटः पक्षे अपि रूपं भवेत् खलु ईटः पक्षे मामवीतु इति मामोतु इति ईडभावपक्षे तादङः पक्षे मामूतात् इति मूले मामूतात् व्याख्यातः अपि कथयति मामूतात् कथयति ङित्वान्न गुणः द्विवचने कथयति मामूतां बहुवचने कथयति मामवतु सम्यक् अग्रे मध्यमपुरुषस्य एकवचने कथयति मामूहि इति कथयति व्याख्याता ऊठी हेरपित्वेन ङित्वान्न गुणः द्विवचने कथयति मामुतात् नैव तातङः पक्षे मध्यमपुरुषे कथयति मामुतात् द्विवचने कथयति मामुतं बहुवचने कथयति मामुता सम्यक् एवमेव आम् तत्र उत्तमपुरुषे कथयति मूले मामवानि तत्र व्याख्याता कथयति मामवानि इति आटः पित्वा दङित्वान्न गुणः अङित्वात् गुणः गुणः भवत्येव इति भावः ततः अवादेशोऽपि भवति खलु मामवानि इति मामव आनि द्विवचने कथयति मामवाव बहुवचने कथयति माम मामवाम इति लोट्लकारः लङि कथयति लङस्तिप्याः अमामोत् इति एवं खलु एतद् ईडभावपक्षे अस्ति ईटः पक्षे अपि अत्र रूपं द्रष्टव्यं तत् किम् अमामवीत् इति द्विवचने कथयति अमामूतां मूले तु अमामोत् इति अस्ति एवं खलु मूले अमामोत् इति तत्र किं कथयति व्याख्याता कथम् आरब्धवान् लङस्तिप्याः अमामोत् एवमेव अमामोत् इति भवति ईडभावपक्षे ईटः पक्षे तु अमामवीत् इति भवति द्विवचने व्याख्यात्रा उच्यमानं वर्तते अमामूतां बहुवचने अमामवुः सिप्याः नाम मध्यमपुरुषस्य एकवचने अमामोः इति भवति मूले प्रदत्तमस्ति खलु द्विवचने अमामूतं बहुवचने अमामूता लिङि मामव्यात् इति कथयति एवं खलु तर्हि लङ्लकारः सम्पन्नः खलु मूले अमामोः अमामोत इति मध्यमपुरुषस्य सम्पन्नानि व्याख्यायाम् उत्तमपुरुषस्य लङि मूले रूपाणि दत्तानि सन्ति पश्यन्तु किम् अमामवम् अमामाव अमामूमा इति सम्यक् बहुवचने ऊठ् भवति उत्तमबहुवचने अमामूमा इति भवति गुणः तु न भवति एवं खलु इदानीम् अग्रे विधिलिङ्लकारः भवति कथयति व्याख्याता लिङि मामव्यात् मामव्यात् मामव्यातां मामव्युः मामव्याः मामव्यातं मामव्याता मामव्यां मामव्याव मामव्याम एवं खलु आशीर्लिङि मामव्यात् मामव्यातं मामव्यास्तां मामव्यासुः मामव्याः मामव्यास्तं मामव्यास्ता मामव्यासं मामव्यास्व मामव्यास्म एवं खलु अग्रे कथयति लुङि अस्ति जो प्रत्येति नित्यमीट् एवं खलु अमामवीत् अमामावीत् अतो हलादेर्लघु इति पुरस्कृत्य कथयन्नस्ति एषः अमामवीत् अमामावीत् अस्तु तदेव वृद्धिपक्षे वृद्ध्यभावपक्षे एकं वदामः वृद्धिपक्षे एकं वदामः अतो हलादेर्लघोः एवं खलु अमामवीत् अमामावीत् अमामविष्टाम् अमामाविष्टाम् अमामविषुः अमामाविषुः अमामवीः अमामावीः अमामविष्टम् अमामाविष्टम् अमामविष्ट अमामाविष्ट अमामविषि अमामाविषि अमामविषम् अमामाविषम् अमामविश्व अमामाविश्व अमामविष्म अमामाविष्म
सम्यक्। ततः अग्रे लृङ्लकारः भवति। अमामविष्यत्, अमामविष्यताम्, अमामविष्यन्, अमामविष्यः, अमामविष्यतम्, अमामविष्यत, अमामविष्यम्, अमामविष्याव, अमामविष्याम इति इमानि रूपाणि भवन्ति। ततः अग्रे कथयति ज्वरतेस्तु जाज्वरीति जाजूर्ति इत्यादि। एवमेवं तत्र सूत्रे तत्र ज्वरधातुः अपि अस्ति खलु। ज्वरत्वर श्रीव्यविमवामपधायाश्च, एवं खलु। इमानि रूपाणि यद्यपि मूलेन दत्तानि सन्ति तथापि अस्माभिः अत्र रूपाणि वक्तव्यानि सन्ति। कथयति जाज्वरीति जाजूर्ति, एवं खलु। इति लटि प्रथमपुरुषस्य एकवचने, द्विवचने जाजूर्तः, बहुवचने जाज्वरति इति रूपं, मध्यमपुरुषे जाज्वरीषि, एवं जाज्वरीषि जाजूर्षि, एवं खलु। ततः जाजूर्थः जाजूर्थ, एवं खलु। उत्तमपुरुषे जाज्वरीमि जाजूर्मि जाजूर्वः जाजूर्मः, लिटि क्रीलिटि जाज्वराञ्चकार जाज्वराञ्चक्रतुः जाज्वराञ्चक्रुः जाज्वराञ्चकर्थ जाज्वराञ्चक्रतुः जाज्वराञ्चक्र जाज्वराञ्चकार जाज्वराञ्चक्र जाज्वराञ्चक्रुः जाज्वराञ्चक्रिम, भुविलिटि जाज्वरां बभूव जाज्वरां बभूवतुः जाज्वरां बभूवुः जाज्वरां बभूविथ जाज्वरां बभूवथुः जाज्वरां बभूव जाज्वरां बभूव जाज्वरां बभूविव जाज्वरां बभूविम, असिलिटि जाज्वरामास जाज्वरामासतुः जाज्वरामासुः जाज्वरामासिथ जाज्वरामासथुः जाज्वरामास जाज्वरामास जाज्वरामासिव जाज्वरामासिम, लुटि जाज्वरिता जाज्वरितारौ जाज्वरितारः जाज्वरितासि जाज्वरितास्थः जाज्वरितास्थः जाज्वरितास्मि जाज्वरितास्वः जाज्वरितास्मः, लृटि जाज्वरिष्यति जाज्वरिष्यतः जाज्वरिष्यन्ति जाज्वरिष्यसि जाज्वरिष्यत्थः जाज्वरिष्यथ जाज्वरिष्यामि जाज्वरिष्यावः जाज्वरिष्यामः। ततः अग्रे भवति लोट्लकारः जाज्वरीतु इति ईटः पक्षे, जाजर्तु जाजूर्तु इति ईडभावपक्षे, मध्यमपुरुषे ज्व नैव, अत्र तातङ्गः पक्षे अपि भवेत् खलु। जाज्वरीतु इति ईटः पक्षे, जाजूर्तु इति ईडभावपक्षे, जाजूर्तात् इति ईडभावपक्षे, क्षन्तव्यं तातङ्गः पक्षे इति प्रथमपुरुषस्य एकवचने, द्विवचने जाजूर्तां, बहुवचने जाजूरतु, एवं खलु। मध्यमपुरुषे जाज्वराणि, एवं खलु। ततः जाज्वराव जाज्वराम, उत्तमपुरुषे तत्र उत्तमपुरुषे उक्तानि खलु। अग्रे लङ्लकारः भवति अजाज्वरीत् इति ईटः पक्षे, अजाज्वः इति ईडभावपक्षे, एवं खलु। द्विवचने तत्र अजाज्वरतां, बहुवचने अजाज्वरुः, सम्यक्। मध्यमपुरुषे अजाज्वरीः इति ईटः पक्षे, ईडभावपक्षे अजाज्वः इति, द्विवचने तत्र अजाजुरुतम् अजाज्वरतम् अजाज्वरत, एवं खलु। उत्तमपुरुषे अजाज्वरम् अजाज्वराव अजाज्वराम। ततः विधिलिङ्गि जाज्वर्या जाज्वर्यास्ता जाज्वर्या जाज्वर्यातां जाज्वर्युः जाज्वर्याः जाज्वर्यातं जाज्वर्यात जाज्वर्यां जाज्वर्याव जाज्वर्याम। आशीर्लिङ्गः पक्षे
जाज्वर्यात् जाज्वर्यास्तां जाज्वर्यासुः जाज्वर्याः जाज्वर्यास्तं जाज्वर्यास्ता जाज्वर्यासं जाज्वर्यास्व जाज्वर्यास्म लुङि अजाज्वरीत् अजाज्वरिष्टाम् अजाज्वरिषुः अजाज्वरीः अजाज्वरिष्टम् अजाज्वरिष्टा अजाज्वरिषम् अजाज्वरिष्व अजाज्वरिष्म लृङि अजाज्वरिष्यत् अजाज्वरिष्यताम् अजाज्वरिष्यन् अजाज्वरिष्यः अजाज्वरिष्यतम् अजाज्वरिष्यता अजाज्वरिष्यम् अजाज्वरिष्याव अजाज्वरिष्याम इति इमानि रूपाणि अत्र भवन्ति। अग्रे त्वर इत्यपि अस्ति खलु, तस्यापि कथयति किम्? त्वरतेस्तु तात्वरीति तातूर्ति इत्यादि इति ग्रन्थकारः कथयति। अतः रूपाणि वदामः, यतः मूले सूत्रेपि धातुः अस्ति खलु, अतः वदामः। तात्वरीति इति ईडः पक्षे, तातूर्ति इति ईडभावपक्षे, एवं खलु। ततः द्विवचने तातूर्तः, बहुवचने तातुरति, तातूरति इति, एवं खलु। मध्यमपुरुषे तात्वरीषि तातूर्षि, एवं खलु। तातूर्तः तातूर्थः तातूर्थः, तात्वरीमि तातूर्मि तातूर्वः तातूर्मः, एवं किल। तदनन्तरं लिटि क्रीलिटि तात्वराञ्चकार तात्वराञ्चकृतुः तात्वराञ्चक्रुः तात्वराञ्चकर्थ तात्वराञ्चकृथुः तात्वराञ्चक्र तात्वराञ्चकार तात्वराञ्चकर तात्वराञ्चकृव तात्वराञ्चकृम भुविलिटि तात्वरां बभूव तात्वरां बभूवतुः तात्वरां बभूवुः तात्वरां बभूविथ तात्वरां बभूवथुः तात्वरां बभूव तात्वरां बभूव तात्वरां बभूविव तात्वरां बभूविम असिलिटि तात्वरामास तात्वरामासतुः तात्वरामासुः तात्वरामासिथ तात्वरामासथुः तात्वरामास तात्वरामास तात्वरामासिव तात्वरामासिम लुटि तात्वरिता तात्वरितारौ तात्वरितारः तात्वरितासि तात्वरितास्थः तात्वरितास्थ तात्वरितास्मि तात्वरितास्वः तात्वरितास्मः लृटि तात्वरिष्यति तात्वरिष्यतः तात्वरिष्यन्ति तात्वरिष्यसि तात्वरिष्यथः तात्वरिष्यथः तात्वरिष्यामि तात्वरिष्यावः तात्वरिष्यामः लोटि ईटः पक्षे तात्वरीतु ईडभावपक्षे तातूर्तु तातङः पक्षे तात्वरतात् तात् एवं तातूर्तात् इति सम्यक्। द्विवचने तत्र तातूर्ताम् एवं खलु, तत्र ऊठि सति तातूर् इति जायते खलु धातुः, तातूर्तां तातूरतु इति बहुवचने। मध्यमपुरुषे तातूर्हि, एवं खलु। ततः आम्, यतोहि अत्र नाम अस्मिन् सूत्रे तत्र उपधावकारयोः ऊठ विधीयते खलु। अतः द्वर् इत्यत्र उपधा अस्ति अकारः, ततः पूर्वमस्ति वकारः, अतः अनयोः द्वयोः उ इति भवति। अतः तातूर् इति जायते धातुः ऊठः अनन्तरं तत्र तत्र सत्सु निमित्तेषु। अतः लोटि प्रथमपुरुषे मध्यमपुरुषे तातूर्हि, एवं खलु। ततश्च तातङः पक्षे तातूर्तात्, द्विवचने तातूर्तं बहुवचने तातूर्तम्, उत्तमपुरुषे तातूर्वाणि तातुराणि तातुराव तातुराम, एवं रूपाणि। ततः लङि ईटः पक्षे प्रथमपुरुषे एकवचने अतात्वरीत्, तदभावपक्षे अतात्वः इति, द्विवचने अतातुरताम् अतातूर्तां बहुवचने अतातुरुः अतात्, एवं खलु। तत्र अतात्वरुः इति भवेत्, यतोहि निमित्ताभावे तत्र ऊठपि न स्यात् खलु, यतोहि झस्य अत् भवति तत्र बहुवचने। सम्यक्। मध्यमपुरुषे अतात्वरीः ईडभावपक्षे अतात्वः इति,
द्विवचने अतातूर्व अतातूर्म, बहुवचने च एवं रूपाणि स्युः। विधिलिङ्गे तात्पर्यात् तात्पर्यास्तां तात्पर्यात् तात्पर्यातां तात्पर्युः तात्पर्याः तात्पर्यातं तात्पर्यात तात्पर्यां तात्पर्याव तात्पर्याम। आशीलिङ्गे तात्पर्यात् तात्पर्यास्तां तात्पर्यासुः तात्पर्याः तात्पर्यास्तं तात्पर्यास्त तात्पर्यासं तात्पर्यास्व तात्पर्यास्म। ततः लुङि अतात्वरीत् अतात्वरिष्टाम् अतात्वरिषुः अतात्वरीः अतात्वरिष्टम् अतात्वरिष्ट अतात्वरिषम् अतात्वरिष्व अतात्वरिष्म। लृङि अतात्वरिष्यत् अतात्वरिष्यताम् अतात्वरिष्यन् अतात्वरिष्यः अतात्वरिष्यतम् अतात्वरिष्यत अतात्वरिष्यम् अतात्वरिष्याव अतात्वरिष्याम इति त्वर धातु नाम इत्वरा सम्भ्रम इति धातोः रूपाणि इमानि पुनः पुनः अतिशयेन वा त्वरति इत्येतस्मिन् अर्थे अस्माभिः दृष्टानि। सम्यक्। अग्रे कथयति स्रिवेस्तु से स्रवीति। एवं खलु ईडभावे तु ऊठि से स्रोति इत्यादि। एवं खलु अतः तत्र से स्रवीति इति ईटि सति नाम ऊठ न भवति इति भावः। ईडभावः सति ईडभावे सति से स्रोति इति भवति। एवं खलु तर्हि अत्र से स्रू इति भवति खलु तत्र ऊठ च क्वौ झलि अथवा अनुनासिके परतः एव भवति। एवं किल द्विवचने झलपरकत्वम् अस्ति खलु अतः धातुः से स्रू इत्येव तिष्ठति। अतः द्विवचने से स्रूतः, बहुवचने ऊठ न भवेत् खलु अतः से स्रिवुः झस्य इदादेशः भवति खलु से स्रिव इति से स्रिव इत्यस्मात् झि झस्य अदादेशः से स्रिव अत् से स्रिव अति से स्रिवति एवं बहुवचने किं रूपं से स्रिवति इति। मध्यमपुरुषे ईटः पक्षे से स्रवीषि तदभावपक्षे से स्रोषि, द्विवचने से स्रूथः बहुवचने से स्रूथ, उत्तमपुरुषे से स्रवीमि इति ईटः पक्षे ईडभावपक्षे से स्रोमि। मकारः एवं भविष्यति मकारः अनुनासिके अन्तर्भवति खलु अतः ऊठ् भवति गुणः च से स्रोमि। द्विवचने वसि परतः निमित्ताभावात् नियमगणनम् एषः वकारः यः वर्तते सः झलादौ अनुनासिके च नान्तर्भवति अतः द्विवचने न भविष्यति। द्विवचने तर्हि कथं से श्री व वस् लोपव्योरोलि से श्रीवः, बहुवचने तु भविष्यति से श्रूमः एवं रूपाणि अवगन्तव्यानि इति लट्लकारे। लिटि तत्र सेस्रेवाञ्चकार सेस्रेवाञ्चकृतुः सेस्रेवाञ्चक्रुः सेस्रेवाञ्चकर्थ सेस्रेवाञ्चक्रतुः सेस्रेवाञ्चक्र सेस्रेवाञ्चकार सेस्रेवाञ्चकृप सेस्रेवाञ्चकार सेस्रेवाञ्चक्र सेस्रेवाञ्चक्रिव सेस्रेवाञ्चक्रिम चक्रिमा भूविलिटि सेस्रेवां बभूव सेस्रेवां बभूवतुः सेस्रेवां बभूवुः सेस्रेवां बभूविथ सेस्रेवां बभूवथुः सेस्रेवां बभूव सेस्रेवां बभूव सेस्रेवां बभूविव सेस्रेवां बभूविम असिलिटि सेस्रेवामास सेस्रेवामासतुः सेस्रेवामासुः सेस्रेवामासिथ सेस्रेवामासथुः सेस्रेवामास सेस्रेवामास सेस्रेवामासिव सेस्रेवामासिम। सम्यक्। ततः लोटि सेस्रेविता सेस्रेवितारुः सेस्रेवितारः सेस्रेवितासि सेस्रेवितास्थः सेस्रेवितास्थः सेस्रेवितास्मि सेस्रेवितास्वः सेस्रेवितास्मः। लृटि सेस्रेविष्यति सेस्रेविष्यतः सेस्रेविष्यन्ति सेस्रेविष्यसि सेस्रेविष्यत्थः सेस्रेविष्यथः
सेस्रे विष्यामि सेस्रे विष्यावः सेस्रे विष्यामः। लोटि सेस्रवीतु इति ईटः पक्षे। ईडभावपक्षे सेस्रोतु। तातङः पक्षे तत्र सेस्रोतात् ऊट् भवेत् वा? यतोहि तातङः तकारः परन्तु गुणः न भवेत्। सेस्रूतात् इति स्यात्। तद् तातङित् अस्ति खलु, सेस्रूतात् इति भवेत् इति चिन्तयामि। परिष्करणीयं भवद्भिः श्रोतृभिः। अस्तु, द्विवचने तत्र सेस्रूतां, बहुवचने सेस्रवतु न भविष्यति ऊट्, यतोहि अग्रे अकारः भवति झस्य अदादेशलब्धः। एवं खलु। मध्यमपुरुषे सेस्रवीः पक्षे सेस्रोतु, सेस्रवीः पक्षे सेस्रोः, नाम ईड अभावपक्षे। एवं खलु। ततः आम्, तत्र ईडभावपक्षे ईड् तु न भवेदेव खलु। अत्र तु लोटि न भवति मध्यमपुरुषे ईडा, अतः अत्र तु ईडभावपक्षे एव रूपं सेस्रूहि। एवमेवं सेसपिच्च इति सेस्रूहि इति सम्यक्। तदनन्तरं तातङः पक्षे सेस्रुतात्, द्विवचने सेस्रुतं, बहुवचने सेस्रुता, उत्तमपुरुषे सेस्रवाणि सेस्रवाव सेस्रवाम सेस्र एवम् आट् भवति खलु, अतः। अस्तु, तदनन्तरं लङि इटः पक्षे असेस्रवीत् इति प्रथमपुरुषस्य एकवचने, ईडभावपक्षे असेस्रेव, द्विवचने आम्, तत्र असे कथं प्रक्रिया नाम असेस्रूताम् इति भवेत् खलु, बहुवचने असेस्रवः असेस्रवुः इति। एवं खलु। मध्यमपुरुषे असेस्रवीः इति ईटः पक्षे, ईडभावपक्षे असेस्रोः। एवं खलु। द्विवचने असेस्रूतं, बहुवचने असेस्रूता, उत्तमपुरुषे असेस्रवाम् असेस्रवं, द्विवचने असेस्रवाम् असेस्रवाव असेस्रवाम। एवं वा? सेस्रिव इति खलु। तर्हि उत्तमपुरुषे एकवचने तु सेस्रिव अडागमः तु भविष्यत्येव, असेस्रिव अम् असेस्रिवम्। एवं खलु। ईटः पक्षे न। अस्तु, ईटः पक्षे उत्तमपुरुषस्य एकवचने रूपं भवेत् वा? असेस्रवम् द्विवचने असेस्रुवाव नैव असेस्रवाव, बहुवचने असेस्रुवाम। नैव, यङ् नुमन्तः धातुः अस्ति खलु, सेस्रिव, तस्मात् वस् प्रत्ययः द्विवचने। एवं खलु। निमित्ताभावे ऊठ् अपि न, अतः वलोपः। असेस्रिव इत्येव। बहुवचने तु असेस्रुम इति भविष्यति। एवं बहुवचने तु ऊठ् भविष्यत्येव। समीचीनं। ततः विधिलिङि सेस्रिव्यात् सेस्रिव्यातां सेस्रिव्युः सेस्रिव्याः सेस्रिव्यातं सेस्रिव्यात सेस्रिव्यां सेस्रिव्याव सेस्रिव्याम। आशीर्लिङि सेस्रिव्यात् सेस्रिव्यास्तां सेस्रिव्यासुः सेस्रिव्याः सेस्रिव्यास्तं सेस्रिव्यास्ता सेस्रिव्यासं सेस्रिव्यास्व सेस्रिव्यास्म। ततः लुङि असेस्रेवीत् असेस्रेविष्टाम् असेस्रेविषुः असेस्रेवीः असेस्रेविष्टम् असेस्रेविष्ट असेस्रेविषम् असेस्रेविश्व असेस्रेविष्म। लृङि
असेस्रेविष्यत् असेस्रेविष्यताम् असेस्रेविष्यन् असेस्रेविष्यः असेस्रेविष्यतम् असेस्रेविष्यत असेस्रेविष्यम् असेस्रेविष्याव असेस्रेविष्याम। समीचीनम्। इमानि तत्र रूपाणि भवन्ति। तर्हि ज्वरत्वर स्रिवि अवि अव इत्यपि अस्ति खलु। ज्वरत्वर स्रिवि अवि ज्वरत्वर स्रिवि अवि मव मव धातोः तु दृष्टानि रूपाणि। अवि इत्येतस्मिन् विषये अग्रे कथयति किम् अवतेस्तु यङभावात् क्विप्युदाहरणम्। एवम् अव अजादिः अस्ति खलु, अतः तत्र तु यङ् न सम्भवति। हलादेः एव यङ् सम्भवति। यङ् एव नास्ति तर्हि यङ्लुक् अपि कथम् एवं खलु। अतः कथयति अवतेस्तु यङभावात् यङ् न भवति। क्विपि उदाहरणं नाम क्विपि परतः ज्वरतुर् इत्यादिना सम्प्रसारणं भवति इति भावः। कथयति ऊः उवौ उवः इत्याद्यूह्यं नाम तत्र शब्दरूपाणि भवन्ति इति भावः। अवधातोः क्विप् कृतः सम्प्रसारणम् ऊठ् इति कृतम् ऊ इति जातं तस्य विभक्तिकार्ये कृते सति ऊः इति जायते। एवं खलु। अवति इति ऊः द्विवचने उवौ बहुवचने नाम उवङादेशः भवति बहुवचने उवः इति शब्दरूपाणि इमानि सुबन्तरूपाणि इमानि भवन्ति इति भावः। तिङन्तरूपाणि अत्र न भवन्ति इत्युच्यते। कुतः यङ् एव न भवति खलु नाम यङ्लुकि तिङन्तरूपाणि न भवन्ति इति भावः। एवं खलु। अग्रे तुर्वी कुतः उच्यते अस्मिन् सूत्रे तु तुर्वी इति प्रसङ्गः नास्ति। ज्वरत्वर इति विषयः सम्पन्नः। एवं खलु। अतः अधुना पृथक् धातुः अग्रे स्वीकृतः वर्तते कांश्चन विशेषान् वक्तुकामेन केषाञ्चन विशेषाणां कथनाय ग्रन्थकारेण। तत्र तोतुर्वीति कः धातुः अस्ति तुर्वी हिंसायाम् इति धातुः वर्तते। मूले एवं मूले कथयन्नस्ति धातुं तुर्वी हिंसायाम्। किङ्गणीयः एषः धातुः भुहादिगणीयः एव। तत्र च तूर्वति तूर्वतः तूर्वन्ति इत्यादीनि रूपाणि अस्माभिः पूर्वं साधितानि आसन्। ईदित् धातुः कथयति तो तूर्वीति तुर्व इति अवशिष्यते। तुर्व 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 यङ् तुर्व यङ् लुक् तुर्व तुर्व तु तुर्व अभ्यासगुणः तो तुर्व। कथयति उपधायाञ्चति दीर्घः तो तूर्व इति तीपि च तो तूर्वीति इति रूपं भवति। कथयति अग्रे ईडभावे तु ईडभावे तो तुर्वति इति स्थिते ईडभावे रूपं साधनीयमस्ति अस्माभिः। किं तत्र अग्रे आगमिष्यति तोतोर्ति तोतोर्ति इति रूपम् ईडभावे साधनीयमस्ति। तत्र केचन विशेषाः अत्र उच्यमानाः सन्ति इति स्थिते सूत्रमुच्यते राल्लोपः इति। एवं किल। तत्र कथयति पदच्छेदः ज्ञेयः। तत्र रात् इति पञ्चम्यन्तम् एकं पदं वर्तते। लोपः इति प्रथमान्तं वर्तते। समीचीनं। तत्र कथयति व्याख्याता छो-षूडनुनासिके च इति सूत्रं षूडवर्जम् अनुवर्तते। अनुनासिकस्य कुज्झलोः इत्यतः कुज्झलोरिति च तदाह रेफात् परस्येत्यादिना सूत्रार्थः द्रष्टव्यः। रेफात् परयोः छ्वोः लोपः स्यात् क्वौ झलादौ अनुनासिके च प्रत्यये परतः। रेफात् परतः छ्वोः नाम तत्र छ इत्यस्य वकारस्य च लोपः भवति इति। एतानि निमित्तानि सन्ति। क्वि परतः भवेत् अथवा झल् परतः भवेत् अथवा अनुनासिकः परतः भवेत् तदा कथयति इति वलोपः। का स्थितिः आसीत् तोतुर्व ति इति स्थितिः आसीत्। अतः तोतुर् ति इति स्थितिः लब्धा। कथयति लघुपदगुणः तोतोर्ति तोतोर्ति इति सिद्धम्। एवं खलु।
इति रूपं तु सिद्धं, परन्तु प्रकृते गुणनिषेधमाशङ्क्य गुणनिषेधाशङ्काव्याजेन, नाम यथा पूर्वं ग्रन्थकारस्य शैली भवति खलु, नाम अयं तत्र किमित्युच्यते, शङ्काव्याजेन सूत्राणि बोधयति, तद्वदेव तादृशमेव कञ्चन उपायम् अत्र पुरस्कृत्य, नाम यथा अस्माभिः प्रकृते लघुपदगुणः विहितः खलु, तस्य लघुपदगुणस्य निषेधः तु अत्र न धातुलोपार्थधातुः इति पठिष्यमाणेन सूत्रेण न भवति। कुतः न भवति? तत्र कारणं वक्ष्यते, परन्तु आदौ अस्माभिः तत्र सूत्रं पठनीयं वर्तते। तत्र लघुपदगुणः एतावत् पर्यन्तं मूले उक्तं वर्तते। तत्र इदमपि उक्तमेव व्याख्याता वलोपे इति, तथा च तोतुर्ति इति स्थिते उकारस्य लघुपदगुणः तिपः पित्वेन अङित्वादित्यर्थः। अधुना सूत्रम् अग्रे पठामः। न धातुलोप आर्धधातुके इति। तत्र न इति अव्ययपदं भवति। ततः धातुलोपः, धातुलोपे, अत्र शाकल्यलोपव्यवस्था द्रष्टव्या। धातुलोपे सप्तम्यन्तं पदं भवति, सप्तमीविभक्तेः एकवचनान्तं भवति। आर्धधातुके इति अपि सप्तम्यन्तं पदं भवति। तत्र धातुं लोपयति इति धातुलोपः। यथा ढ्रलोपे पूर्वस्य दीर्घोणः इत्यत्र विग्रहः कृतः आसीत् खलु, ढरेफौ लोपयति इति तथा। अतः धातुं लोपयति इति धातुलोपः, तस्मिन् धातुलोपे सम्यक् व्याख्याता कथयति। इको गुणवृद्धिः इत्यनुवर्तते, समीचीनं। तत्र धातुलोपे सति इकः गुणवृद्धिः नस्तः आर्धधातुके परतः इत्यर्थः, एवं खलु। इत्यर्थे अत्र कश्चन विचारः आरब्धः अस्ति, पश्यन्तु। मूले सूत्रार्थः तु स्पष्टः एव अस्ति, सूत्रार्थविषये अग्रे वक्ष्यते, ततः पूर्वम् अन्ये केचन विचाराः उच्यमानाः सन्ति। नाम एवं यदि सूत्रार्थः क्रियेत तर्हि किं स्यात् इत्युच्यमानं वर्तते। कथयति, तत्र धातुलोपे सति इको गुणवृद्धिः, धातुलोपे सति इको गुणवृद्धिः नस्तः आर्धधातुके परतः इत्यर्थे, नाम एवम् अर्थः यदि एवम् इति अर्थे सति, नाम अयम् अर्थः क्रियते यदि, कथयति, लूञधातोः यङन्तात् पचि, लू य पच्, यङि सति द्वित्वं भवति खलु, लूलूय लोलूय लोलूय इति भवति खलु, लोलूय अच्, क्षन्तव्यः, यङन्तात् पचाद्यचि, एवं लोलूय अच्, यङो लुकि, एवं यङ्लुङन्ति यङ्लुङि एव इदमुच्यमानं वर्तते। लोलु उङादेशः भविष्यति उकारस्य, लोलुव इत्यत्र गुणनिषेधाभावप्रसङ्गात्, नाम प्रकृते गुणनिषेधः स्यात्, एवं खलु। कथयति, अत्र धात्ववयवस्य यङः लोपे अपि धातोर्लोपाभावात्, एवं खलु। नाम धात्ववयवः यः यङ् वर्तते सः लुप्तः वर्तते, धातोः लोपः तु अत्र न जातः वर्तते, एवं खलु। नाम एवं रीत्या सूत्रार्थः यदि क्रियते तर्हि तत्र उच्यमानं वर्तते, नाम गुणनिषेधः भावप्रसङ्गात्, नाम गुणनिषेधस्य अभावप्रसङ्गकारणात् अत्र धात्ववयवस्य यङः लोपे अपि धातोर्लोपाभावात्। धातोः यङः लोपः जातः चेदपि धातोः लोपः तु न जातः अस्ति, धात्ववयवभूतः यङ् लुप्तः वर्तते, न तु धातुरेव लुप्तः वर्तते। समग्रः धातुस्तु न लुप्तः वर्तते खलु, अतः अभ्यासस्य गुणः तु भवत्येव, एवं खलु। यदि तदेव धातुलोपे सति इकः गुणवृद्धिः नस्तः,
आर्धधातुके परे इति यदि उच्येत सम्यक्। अतः लोलुवः इत्यादयः प्रयोगाः सिद्ध्यन्ति। अग्रे कथयति धात्ववयवलोपे सति इत्यर्थे तु अधुना पूर्वं यः सूत्रार्थः कृतः अधुना च यः सूत्रार्थः उच्यमानः अस्ति सूक्ष्मतया पश्यन्तु उभयोः कः भेदः अस्ति कथयति क्षन्तव्यः। धात्ववयवलोपे सति तु सति इत्यर्थे तु शीङ् धातोः त्रिचि शीत्रि शयिता इत्यत्र गुणो न स्यात् एवं खलु कथयति तत्र धात्ववयवङकारलोपसत्वात् एवं खलु शीङ् इति धातोः नाम शीङ् इति धातोः अवयवः ङकारः अस्ति खलु तस्य लोपसत्वात् यद्यपि अनुबन्धविनिर्मुक्तस्य एव ग्रहणं क्रियते परन्तु तस्य अनुबन्धत्वेन वा तत्र अवयवत्वं तस्य अस्ति एव खलु यदि धात्ववयवलोपे इति उच्येत अतः ङकारस्य लोपसत्वात् तर्हि तत्र गुणः न स्यात् यदि एवं रीत्या सूत्रार्थः क्रियते तर्हि अग्रे कथयति आर्धधातुके परे यः धात्ववयवलोपः तस्मिन् सति इत्यर्थे क्नोपयतीत्यत्रापि गुणनिषेधः स्यात् परन्तु तत्र तु गुणः अपेक्षितः एवं खलु क्नुयि इति धातुः भवति खलु अत्र अतः आर्धधातुके परे धात्ववयवलोपः तस्मिन् सति इत्यर्थे क्नोपयति इत्यत्र गुणनिषेधः क्नूप् इति अस्ति तत्र ऊकारस्य अपि गुणनिषेधः स्यात् परन्तु गुणस्तु अपेक्षितः अतः एवं रीत्या सूत्रार्थकरणं न युज्येत अग्रे कथयति कथं कथयति तत्र यकारलोपस्य आर्धधातुकपरकत्वसत्वात् इत्यतः व्याचष्टे अतः विशेषेण सूत्रार्थं व्याख्याति नाम यथा सूत्रार्थः अपेक्षितः तथा सूत्रस्य अर्थम् अत्र युक्त्या प्रस्तौति इति तत्र कथयति धात्वंशलोपनिमित्ते इति पश्यन्तु मूले सूत्रार्थः कृतः खलु धात्वंशलोपनिमित्ते आर्धधातुके परे नाम तादृश आर्धधातुकसंज्ञकः यः धातोः अंशस्य लोपाय निमित्तं भवति धात्वंशलोपनिमित्ते आर्धधातुके परे इको गुणवृद्धि न स्तः एवं खलु तर्हि आदौ मूलतः स्पष्टं कुर्मः यद्यपि व्याख्याता कथयिष्यति यतः अन्ये मध्ये अत्र अन्यानि दलप्रयोजनानि सन्ति तत्र कदाचित् वयं विषयात् बहिः न गच्छेम तत्र तोतुर्ति इति खलु आसीत् स्थितिः तोतुर्वति इत्यवस्थायां वकारलोपः क्रियते वकारलोपानन्तरं लघुपदगुणः इत्युक्तं खलु तोतुर्ति इत्यवस्थायां तर्हि तत्र किमुच्यते मूले इह इति नेहनिषेधः दिवादिनाम् अनार्धधातुकत्वात् नाम यः परतः तिप् वर्तते सः तु आर्धधातुकसंज्ञकः नास्ति यद्यपि धात्वंशलोपनिमित्तभूतः अयं तिप् अस्ति तस्य तिपः तकारः अस्ति कुतः लोपविवर्वलित्यनेन खलु वकारः कृतः वकारस्य लोपः कृतः वकारः च धात्वंशः वर्तते तद्धात्वंशनिमित्तभूतः तिपः तकारः अस्ति परन्तु सः सार्वधातुकः नास्ति सः तु आर्धधातुकः अस्ति अतः प्रकृते अयं निषेधः न प्रवर्तते अतः गुणः भवत्येव तोतोर्ति इति रूपं भवति इति यद्यपि अग्रे कथयिष्यति परन्तु ततः पूर्वं न धातुलोप आर्धधातुके इति सूत्रस्य यः अर्थः युक्त्या साधितः वर्तते तत्सम्बद्धं विशेषं कथयन्नस्ति किं कथयति धातुं लोपयतीति धातुलोपः एवं खलु कर्मण्यण यः विग्रहः पूर्वं मया उक्तः आसीत् धातुलोपनिमित्ते आर्धधातुके परे इति यावत् लोलुव इति उदाहरणं धात्वंशनिमित्ते आर्धधातुके परतः यथा अचि परे धात्वंशः तत्र यङः लुक् भवति खलु तदेव कथयन्नस्ति लूयधातोर्यङन्तात् पचाद्यचि
यङोचि च इति अच् प्रत्ययमाश्रित्य यङो लुकि अच् प्रत्ययमाश्रित्य एवं किमस्ति इति अच् प्रत्ययमाश्रित्य यङो लुकि अच् प्रत्ययमाश्रित्य प्राप्तः गुणः अनेन निषिध्यते। अन्यथा लो लो पुनः अवादेश लो लव इति स्यात्। गुणे निषिद्धे तु पुनः उमङादेशः सावकाशः भवति, अतः लोलुवः इत्येव भवति इति भावः। सम्यक् इति गुणविषये उक्तम्। अग्रे कथति मरीमृज नाम मृज धातोः मरीमृज इत्यत्र तु वृद्धिनिषेधोदाहरणं। सम्यक् अत्र मरीमृज अच् नाम अच् प्रत्ययः परतः भवति। अत्रापि धात्वंशलोपनिमित्तभूतः एषः अच् भवति यङोचि च इत्यस्य प्रवृत्त्यर्थम् इति भावः। सम्यक् एतेन शीङ् इत्यत्रापि नियमनं भवति। किमुच्यते धात्वंशलोपनिमित्ते अचि परे धात्वंशलोपनिमित्ते आर्धधातुके परे यथा अच् इत्येतस्य आर्धधातुकं यथा अच् इति अस्ति तस्य आर्धधातुकत्वं खलु तद् त्रिचः अपि आर्धधातुकत्वं भवति। अतः अग्रे पृच्छति किं धात्विति किं शीङ् शयिता धात्वंशलोपनिमित्ते इति कुतः उच्यते तर्हि तत् शीङ् शयिता कथयति इह उत्सृष्टानुबन्धस्य धातुत्वं न तु सानुबन्धस्य इति कैयटादिमते तु धातुग्रहणं स्पष्टार्थम् धात्वंशलोपनिमित्ते सति शीङ् इत्यत्र यः ङकारः अस्ति सः धात्वंशभूतः नास्ति। धातुः तु धात्वोः तु अनुबन्धविनिरुक्तस्य एव ग्रहणं खलु क्रियते, अतः शी इति भवति। अस्तु यदि धात्ववयवत्वेन ङकारः स्वीकृतः चेदपि धात्वंशलोपनिमित्ते आर्धधातुके परतः तर्हि चेदपि नाम स्वीकुर्मः चेदपि तर्हि शीङ् इत्येतस्य यः ङकारः अस्ति तस्य ङकारस्य लोपार्थं परतः आर्धधातुकत्वम् अपेक्षितमिति नास्ति खलु। तत्तु हलन्त्यम् इत्यनेनैव लुप्यते खलु। अतः प्रकृतगुणनिषेधः न भवति। यतोहि धात्वंशलोपनिमित्तन्न भवति परतः विद्यमानः त्रिच् शयिता इत्यत्र इति भावः। कैयटमतं कथयति इह उत्सृष्टानुबन्धस्य धातुत्वं न तु सानुबन्धस्य। इह नाम क्व न धातुर्वार्धातुकस्य इत्यत्र इति कैयटमते तु धातुग्रहणं स्पष्टार्थं। तथा चेत् स्पष्टतार्थमेव धातुग्रहणं कृतं वर्तते, प्रयोजनान्तरम् अत्र नास्ति इति भावः। इदं सूत्रं भाष्ये प्रत्याख्यातं हरदत्तेन पुनरुद्धृतं। भाष्ये तु प्रत्याख्यातं वर्तते, हरदत्तेन पुनः अस्य अपेक्षा उक्ता वर्तते। कौस्तुभे तु तदपि दूषयित्वा प्रत्याख्यातमेव नाम भट्टोजिदीक्षितेन हरदत्तमतमपि दूषितं, भाष्यपन्थाः एव अनुसृतः, अतः प्रत्याख्यातं सर्वात्मना इदं सूत्रं प्रत्याख्यातमेव वर्तते। भट्टोजिदीक्षितेनैव शब्दकौस्तुभः इत्याख्यः ग्रन्थः विरचि, अष्टाध्यायीक्रमेण अस्ति सः ग्रन्थः। सम्यक् अतः एवमेव सूत्रार्थः यदि क्रियते तदा एव सर्वत्रापि व्यवस्था भवति इति उच्यमानं वर्तते। भाष्ये प्रत्याख्यानं कृत्वा प्रकारान्तरेण कथमत्र समाधानमुच्यते तदर्थं तु भाष्यमेव द्रष्टव्यम्। प्रायः तत्र इग्लक्षणागुणवृद्धिः एव निषिध्यते इति किमपि अस्ति वा इति द्रष्टव्यं। तद् भाष्येण एव भाष्यं दृष्ट्वा एव ज्ञातुं शक्यते। कथयति इह नेति मूले उक्तं खलु इह इति नेह निषेधः अतिवादिनाम् अनार्धधातुकत्वात् तोर्ति इति विषयः उक्तः एव तत्र व्याख्यातापि कथयन् अस्ति। नेहेति तोर्ति इत्यत्र अयं गुणनिषेधो नेत्यर्थः इत्युच्यते। समीचीनम्। इतः अग्रे सन्ति अत्र विचाराः अन्येपि। एतद् यद्यपि प्रथमपुरुषस्य एकवचने एव अस्माभिः ईटः ईडभावे च रूपाणि साधितानि सन्ति, अन्यानि रूपाणि तुर्वि इत्येतस्य धातोः अस्माभिः साधनीयानि सन्ति। समीचीनम्। अद्यतनपाठम् अत्रैव उपसंहरामः, मङ्गलं कुर्मः। श्रौत्रार्हन्ति चणैर्पुण्यैर्महर्षिभिरहरति पन्तोष्टूयमानोऽप्यगुणो विभुर्विजयतेतराम्
पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च तिङन्ते यङ्लुक् प्रकरणस्यास्य अस्माकं क्रमे एषः 12 पाठः सम्पन्नताङ्गतः। नमः सर्वेभ्यः श्रोतृभ्यः भवेत्।